श्रीमात्रे नमः चतुर्भी श्रीकंठ शिवयुवती पंचभिरपि प्रभिन्ना भी शंभो नवभिरपि मूल प्रकृति चतुश्चत्वारिंशद् वसुदल कला श्रत्रिवलया त्रिरेखा भी साथं तव शरण परिणतः त्वदीयं सौंदर्यं ुहिणगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकस् अमरललना यान्ति मनसा तपोभिदुष्प्रापमपि गिरिशसायुज्य पदवीं नरं वर्षीयां नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वे निबन्धाः कुचकलशविस्रस्तसिचयाः हठा त्रुट्यत्काञ्च्यो विगलितदुकुलायुवतयः चितोषत्पञ्चाशद् विषमधिकपञ्चाशदुदके हुताशे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि चतुष्षष्टिरिति ये मयूखास्तेषामपि परितव पादाम्बुजयुगं शरज्योत्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्रा न स्फटिकघटिका पुस्तककरां चकृन्नत्वा नत्वा, नत्वा कथमिव सन सतां सन्निदते मधुक्षीरा द्राक्ष मधुरिमधुरेणितयः कवीन्द्राणां चेतः कमलवनबालाकपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चिप्रेयस्याः तरुणतरशृङ्गारलहरि गभीराभिर्वाग्ः भी विदधति सतां रञ्जनममी सवित्रीवाचा शशिमनिशिलाचिभर वशिनिया ध्या सहजननी सचिंत यहाँ सकर्त काव्या महता भंगिरुचि भी वचो भीवाग्देवी वदनकमला मोद मधुर तनुछायास्ते तरुण तरण श्रीसरि दिवं सर्वा मुर्वी अरुणिमणिमग्नां स्मरति यः भवन्तस्य क्रस्य ध्वनहरिनिशालीनयनाः सह कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तदथो हरार्थं ध्यायेद्य हरमहिषिते मन्मथकलाम् ससत्यं संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवेन्दुस्तनयुगां किरन्तीमङ्गेभ्यः किरण निकुरुम्बामृतरसं हृदित्वा माधत्ते किमपि रशिला मोतिमिवयः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव वरप्लुष्टां दृष्ट्या सुखायति सुधाधार सिरया श्रीमात्र नम